श्री सीतारामचंद्राभ्यां नमः। श्रीमद्वाल्मीकीय रामायणं बालकांडं सप्ततितमः सर्गः। ततः प्रभाते जनकः कृतकर्मा महर्षिभिः उवाच वाक्यं वाक्यज्ञः शतानन्दं पुरोहितं भ्राता मम महातेजा वीर्यवान् अतिधार्मिकः कुशध्वज इति ख्यातः पुरी मध्य वसच्छुभां वार्याफलकपर्यन्तां पिबन्नीक्षुमतीं नदीं साङ्काश्यां पुण्यसङ्काशां विमानम् इव पुष्पकं तमहं द्रष्टुमिच्छामि यज्ञगोप्ता समे मतः प्रीतिं सोऽपि महातेजा इमां भोक्ता मया सह। एवमुक्ते तु वचने शतानन्दस्य सन्निधौ आगताः केचिद् व्यग्रा जनकस्तान् समादिशत् शासनात् तु नरेन्द्रस्य प्रययुः शीघ्रवाजिभिः समानेतुं नरव्याघ्रं विष्णुमिन्द्राज्ञया यथा साङ्काश्यां ते समागम्य ददृशुश्च कुशध्वजं न्यवेदयन् यथावृत्तं जनकस्य च चिन्तितं तद्वृत्तं नृपतिः श्रुत्वा दूतश्रेष्ठैर्महाजवैः आज्ञया तु नरेन्द्रस्य आजगाम कुशध्वजः स ददर्श महात्मानं जनकं धर्मवत्सलं सोऽभिवाद्य शतानन्दं जनकं चातिधार्मिकं राजार्हं परमं दिव्यम् आसनं सोऽध्यरोहत उपविष्टावुभौ तौ तु भ्रातरावमितद्युति प्रेषयामास तुर्वीरौ मन्त्रिश्रेष्ठं सुदामनं गच्छ मन्त्रीपते शीघ्रं इक्ष्वाकुममितप्रभम् आत्मजैः सह दुर्धर्षम् आनयस्व समन्त्रिणम् औपकार्यं स गत्वा तु रघूणां कुलवर्धनं ददर्श शिरसा चैनम् अभिवाद्यम् इदमब्रवीत् अयोध्याधिपते वीर वैदेहो मिथिलाधिपः स त्वां द्रष्टुं व्यवसितः सोपाध्याय पुरोहितम् मन्त्रिश्रेष्ठवचः श्रुत्वा राजा सर्षिगणस्तथा स बन्धुः अगमत्तत्र जनको यत्र वर्तते राजा च मन्त्रिसहितः सोपाध्यायः स बान्धवः वाक्यं वाक्यविदां श्रेष्ठो वैदेहमिदमब्रवीत् विदितं ते महाराज इक्ष्वाकुकुलदैवतं वक्ता सर्वेषु कृत्येषु वसिष्ठो भगवान् ऋषिः विश्वामित्राभ्यनुज्ञातः सह सर्वैर्महर्षिभिः एष वक्ष्यति धर्मात्मा वसिष्ठो मे यथाक्रमम् तूष्णीं भूते दशरथे वसिष्ठो भगवान् ऋषिः उवाच वाक्यं वाक्यज्ञो वैदेहं सपुरोधसम् अव्यक्त प्रभवो ब्रह्मा
शाश्वतो नित्य अव्ययः। तस्मान्मरीचिः संजज्ञे मरीचेह कश्यपः सुतः विवस्वान् कश्यपाज्जज्ञे मनुर्वैवस्वतः स्मृतः। मनुः प्रजापतिः पूर्वम् इक्ष्वाकुश्च मनोः स्तुतः। तमिक्ष्वाकुम् अयोध्यायां राजानं विद्धि पूर्वकम्। इक्ष्वाकोस्तु सुतः श्रीमान् कुक्षिरित्येव विश्रुतः। कुक्षेरथात्मजः श्रीमान् विकुक्षीरुदपद्यत। विकुक्षेस्तु महातेजा बाणः पुत्रः प्रतापवान्। बाणस्य तु महातेजा अनरण्यः प्रतापवान्। अनरण्यात् पृथुर्जज्ञे त्रिशङ्कुस्तु पृथोरपि। त्रिशङ्कोरभवत्पुत्रो धुन्धुमारो महायशाः। धुन्धुमारान् महातेजा युवनाश्वो महारथः। युवनाश्वसुतश्चासीन् मान्धाता पृथिवीपतिः। मान्धातुस्तु सुतः श्रीमान् सुसन्धिरुदपद्यत। सुसन्धेरपि पुत्रौ द्वौ ध्रुवसन्धिः प्रसेनजित्। यशस्वी ध्रुवसन्धेस्तु भरतो नाम नामतः। भरतात्तु महातेजा असितो नाम जायत। यस्यैते प्रतिराजान उदपद्यन्त शत्रवः। हैहयास्तालजङ्घाश्च शूराश्च शशबिन्दवः। तांशस प्रतियुध्यन् वै युद्धे राजा प्रवासितः। हिमवन्तम् उपागम्य भार्याभ्यां सहितस्तदा। असितोल्पबलो राजा कालधर्मम् उपेयिवान्। द्वे चास्य भार्ये गर्भिण्यौ बभूव तुरिति श्रुतिः। एका गर्भविनाशार्थं सपत्न्यै सगरं ददौ। ततः शैलवरे रम्ये बभूवाभिरतो मुनिः। भार्गवश्च्यवनो नाम हिमवन्तम् उपाश्रितः। तत्र चैका महाभागा भार्गवं देववर्चसं। ववन्दे पद्मपत्राक्षी काङ्क्षन्ति सुतमुत्तमम्। तं ऋषिं साभ्युपागम्य कालिन्दी चाभ्यवादयत्। सताम् अभ्यवदद्विप्रः पुत्रेप्सुं पुत्रजन्मनि। तव कुक्षौ महाभागे सुपुत्रः सुमहाबलः। महावीर्यो महातेजा अचिरात् सञ्जनिष्यति। गरेण सहितः श्रीमान् माशुचः कमले क्षणे। च्यवनं च नमस्कृत्य राजपुत्री पतिव्रता। पत्या विरहिता तस्मात् पुत्रं देवी व्यजायत। सपत्न्या तु गरस्तस्यै दत्तो गर्भजिघांसया। सह तेन गरेणैव सञ्जातः सगरोऽभवत्। सगरस्यासमञ्जस्तु असमञ्जादथांशुमान्। दिलीपोऽंशुमतः पुत्रो दिलीपस्य भगीरथः। भगीरथात् ककुत्स्थश्च ककुत्स्थाच्च रघुस्तथा। रघोस्तु पुत्रः तेजस्वी प्रवृद्धः पुरुषादकः।
कल्माषपादोऽप्यभवत् तस्माज्जातस्तु शङ्खणः सुदर्शनः शङ्खळस्य अग्निवर्णः सुदर्शनात् शीघ्रगस्त्वग्निवर्णस्य शीघ्रगस्य मरुः सुतः मरोः प्रशुश्रुकस्त्वासीत् अम्बरीषः प्रशुश्रुकात् अम्बरीषस्य पुत्रो भून् नहुषश्च महीपतिः नहुषस्य ययातिस्तु नाभागस्तु ययातिजः नाभागस्य बभूवाज अजात् दशरथोऽभवत् अस्मात् दशरथाज्जातौ भ्रातरौ रामलक्ष्मणौ आदिवंशविशुद्धानां राज्ञां परमधर्मिणाम् इक्ष्वाकुकुलजातानां वीराणां सत्यवादिनां रामलक्ष्मणयोरर्थे त्वत्सुते वरये नृप सदृशाभ्यां नरश्रेष्ठ सदृशे दातुमर्हसि। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 70तमः सर्गः।